हरि ओम संस्कृत बालाः संस्कृताध्ययनार्थं हार्दं स्वागतम्। प्राक्तन वीडियो द्वारा वयम् अक्षराधारित पदानि दृष्टवन्तः अतः औ पर्यन्तम्। अद्य वयम् अक्षराधारितानि पदानि पश्यामः, चित्राणि अपि पश्यामः, कोशवर्धनम् अपि करवामः। आदौ स्वागतम्। आरंभं कुर्मः एव साक्षात्। क ख क इति अल्पप्राणाक्षरं, ख इति महाप्राणाक्षरं। क करः करः हस्तः। ख खरः खरः इत्युक्ते गर्दभः इत्यर्थः अस्ति। खरः गर्दभः। कटः क कटः मैट। ख खड्गः खड्गः स्वोर्ड खड्गः। अग्रे ग घ ग इति अल्पप्राणाक्षरं, घ इति महाप्राणाक्षरं। ग गजः गजः। घ घटः घटः। ग गलः गलः थ्रोट। घ घनः घनः मेघः। अग्रे ङ कवर्गस्य पंचमाक्षरं ङ गंगा गंगा ङ। पंकजं पंकजं कमलं। गंगा इति लेखनावसरे संस्कृते वयम् एवमेव लिखामः। गंगा इति ङकारस्य अधः गा इति लेखनं भवेत्। शुद्धं लेखनं तथा भवेत्। पार्श्वेनैव ङकारस्य अधः गा इति भवेत्। पंकजम् इत्यत्रापि अयमेव नियमः अनुसर्तव्यः। अग्रे पश्यता। च अल्पप्राणाक्षरं, छ महाप्राणवर्णः। च चटकः चटकः स्पैरो। छ छत्रं छत्रं। च अल्पप्राणाक्षरं, चरणः चरणः पादः। छ छदनं महाप्राणाक्षरं, छदनं पत्रं पर्णम्। अग्रे ज झ ज प्रथम अल्पप्राणाक्षरं पश्यामः। ज जननी अम्बा माता। झ महाप्राणाक्षरं, झषः झषः मीनः। ज जलम् अल्पप्राणवर्णः, जलम्। झ झर्झरः झर्झरः इति वाद्योपकरणविशेषः। ञ चवर्गस्य पंचमाक्षरं ञ अनुनासिकवर्णः। पञ्च पञ्च। मञ्चः ञ मञ्चः। पञ्च इति लेखनावसरे स्मरन्तु ञकारस्य अधः चकारः। ञकारः प्रथमं भवति, अनन्तरं चकारस्य उच्चारणम्। एवमेव मञ्चः इत्यत्रापि सः एव नियमः। अग्रे ट ठ टवर्गस्य प्रथमवर्णः ट अल्पप्राणाक्षरं। भटः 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 योद्धा। ठ जठरं जठरम् उदरम् इत्यस्मिन् अर्थे। जटा ट जटा इत्यस्ति। ठ कमठः कूर्मः कमठः महाप्राणाक्षरम्। अग्रे ड ढ ड इति अल्पप्राणः वर्णः, ढ इति महाप्राणः वर्णः। प्रथमं ड डमरुः ढक्का इति वदामः। डमरुः ढक्का अत्रैव अस्ति। ढक्का वाद्यविशेषः शिवस्य हस्ते भवति। ढक्का। ड अल्पप्राणाक्षरं डिम्बः डिम्भः
डिम्भः शिशुः, ढोलः ढ ढोलक इति वदामः, ढोलः। अग्रे न टवर्गस्य पञ्चमः वर्णः बाणः, न बाणः। न रणः, रणः युद्धम्। अग्रे त थ तवर्गस्य प्रथमः वर्णः अल्पप्राणवर्णः, त थ महाप्राणवर्णः द्वितीयः। त तरुः, तरुः वृक्षः, पथः, थ पथः मार्गः। त तपनः सूर्यः भानुः, थ रथः, रथः स्यन्दनम्। अग्रे द ध अल्पप्राणवर्णः महाप्राणवर्णः च, द दन्तः, दन्तः। ध धनं, धनं। द दण्डः, दण्डः स्टिक्। ध धरा, धरा भूमिः, धरा पृथिवी। ध महाप्राणः वर्णः। अत्र पश्यता तवर्गस्य अन्तिमः वर्णः न इति अनुनासिकः वर्णः, न नरः, न नरः। न नव, नव संख्या। अग्रे प पवर्गस्य प्रथमः वर्णः अल्पप्राणः वर्णः, फ महाप्राणः वर्णः च। प पनसः, पनसः फलविशेषः। फलं, फ फलं, फलम् इति नास्ति, फलम् इत्येव वदेत्, महाप्राणवर्णः। फलं। प परशुः, प परशुः आयुधविशेषः। फ फणधरः, फणधरः सर्पः, फ महाप्राणवर्णः। अग्रे ब अल्पप्राणवर्णः, भ महाप्राणवर्णः च। ब बकः, ब बकः। भ भवनं, भ भवनं। ब बलीवर्धः अल्पप्राणः, बलीवर्धः ब। भ महाप्राणवर्णः, भषकः शुनकः, भषकः। अग्रे पवर्गस्य अन्तिमः वर्णः मकारः, म मकरः, मकरः। म मयूरः, मयूरः पीकॉक, मयूरः। अग्रे पश्यता य र, य यज्ञः, यज्ञः यागः अध्वरः। र रमा, रमा लक्ष्मीः, रमा श्रीः। य यतिः, यतिः। र रजकः, र रजकः वाशरमैन। अग्रे ल व च, ल लता क्रीपर, लता वल्ली। व वज्रः डायमंड, व वज्रः। ल ललना, ललना कन्या, ललना। व वनम अरण्यम, अटवी व वनम। श ष प्रथमाक्षरं, श द्वितीयाक्षरं ष इति भवेत्, उच्चारणं स्पष्टं। श शकटः, शकटः बुलक कार्ट। ष षट्, षट् संख्या। श शशः, शशः। ष षण्मुखः, षण्मुखः कार्तिकेयः। अग्रे स ह, स सदनं,
स सदनं, ह हंसः हंसः इति भवेत्। स सरः सरः सरोवरः, ह हरिणः ह हरिणः। एवम् अद्य वयं ककारात् आरभ्य हकारपर्यन्तं यानि व्यञ्जनाक्षराणि सन्ति तेषां व्यञ्जनाक्षराणां लेखनं दृष्टवन्तः। पुनश्च अक्षराणि आधृत्य रचितानि पदानि अपि ज्ञातवन्तः, चित्राणि दृष्टवन्तः, शब्दकोशस्य वर्धनमपि कृतवन्तः। भो प्रियाः संस्कृतबालाः, एतानि अक्षराणि लेखितुं जानन्तु, स्पष्टम् उच्चारणमपि कुर्वन्तु, शब्दान् स्मरन्तु, पुनश्च संस्कृतेन सम्भाषणं कुर्वन्तु। शुभमस्तु। पुनः मिलामः। तावत्पर्यन्तं धन्यवादः।